ग्रीक् पुराणकथा रूपधरस्य प्रवासः। ट्राय् नगरस्य राज्ञः वर्धनस्य पुत्रः मोहनः प्रतापनामकस्य ग्रीक् राजस्य पत्नीं भुवनसुन्दरीम् अपहृतवान्। भुवनसुन्दर्याः प्रतिप्राप्त्यर्थं ग्रीक् जनाः नौकया प्रयाणं कुर्वन्तः ट्राय् नगरं प्राप्य ट्राय् नगरस्य आक्रमणं कृतवन्तः। 10 वर्षाणि यावत् निरन्तरं युद्धं प्राचलत्। अनन्तरं काष्ठाश्वस्य साहाय्येन ट्राय् नगरं प्रविश्य ग्रीक् जनैः समग्रस्य ट्राय् नगरस्य लुण्ठनं कृतम् इत्यादीन् विचारान् भुवनसुन्दरी नामिकायाः ग्रीक् पुराणकथायाः द्वारा ज्ञातवन्तः वयम्। ट्राय् नगरस्य उपरि आक्रमणं कृतवत्सु ग्रीक् वीरेषु अन्यतमः रूपधरः यदा युद्धार्थं सन्नद्धः आसीत् तदा एव ज्योतिषिकैः उक्तम् आसीत् यत् ट्राय् नगरं प्रति प्रस्थितः रूपधरः 20 वर्षाणि यावत् स्वदेशं न प्रत्यागमिष्यति इति। 20 वर्षेषु 10 वर्षाणि ट्राय् नगरस्य आक्रमणे एव व्यतीतानि अभवन्। तदनन्तरेषु 10 वर्षेषु रूपधरेण विचित्राः अनुभवाः अनुभूताः। तस्य अनुभवैः युक्ता कथा एतस्याः सञ्चिकातः एव आरभ्यते। ट्राय् नगरतः प्रस्थिताः रूपधरस्य नौकाः समुद्रे अभिमुखम् उत्पन्नस्य वायोः कारणात् उद्दिष्टं स्थानं न प्राप्तवत्यः। वस्तुतः ताभिः दक्षिणदिशि गन्तव्यम् आसीत्, किन्तु वायोः अनुकूल्याभावात् ताभिः उत्तरदिशि गत्वा इस्मोरोस् तीरं प्राप्तम्। इस्मोरोस् तीरे किकोनीजनानां नगरम् अस्ति। रूपधरस्य सैन्यं किकोनीनगरस्य उपरि आक्रमणं कृत्वा समग्रनगरस्य लुण्ठनम् अकरोत्। सैनिकाः किकोनीस्त्रीः, पशून्, तत्रत्यां सम्पत्तिं च विभज्य स्वीकृतवन्तः। अनन्तरं रूपधरः स्वसैनिकान् उक्तवान्, अस्माभिः यावत् शीघ्रम् इतः प्रस्थातव्यम् इति। किन्तु तदीयाः सैनिकाः तस्मिन् समये एव प्रस्थानं न इष्टवन्तः, यतः तस्मिन् दिने विजयोत्सवम् आचरन्तः ते सैनिकाः चिन्तितवन्तः आसन् यत् अद्य यथेच्छं सुरां पीत्वा पशूनां मांसेन विशेषभोजनं सज्जीकरणीयम् इति। अत्रान्तरे नगरात् पलाय्य गताः किकोरीजनाः अन्यान् ग्रामान् गत्वा सहस्राधिकान् सैनिकान् आनीतवन्तः। आगतेषु बहवः साहसिनः वीराश्च आसन्। उषःकाले एव किकोनियोधाः समूहरूपेण आगत्य रूपधरसैन्यस्य उपरि आक्रमणं कृतवन्तः। घोरं युद्धं प्रवृत्तम्। किकोनीजनाः अधिकसङ्ख्याकाः आसन्। किकोनीयोद्धाः वीरावेशेन युद्धं कृतवन्तः। मतः रूपधरसैनिकानां संख्या न्यूना जाता। रूपधरसैनिकाः बहवः मृताः अभवन्। अवशिष्टाः केचन रूपधरसैनिकाः स्वनौकाः आरुह्य ततः पलायनं कृतवन्तः। एवं किकोनीनगरात् पलायिताः ग्रीक् वीराः समुद्रे यदा किञ्चित् दूरं गतवन्तः तदा वायव्यदिक्तः झञ्झावातः आरब्धः। आकाशः मेघैः आवृतः अभवत्। तञ्च दिनं दुर्दिनं जातम्। महता वेगेन वायुः वाति स्म इति कारणतः नौकाः शरवेगेन गच्छन्ति स्म। वायुजलयोः सम्मिश्रणात् पटमयानि अरित्राणि स्फीतानि जातानि। तेन नौकायाः वेगः नितरां प्रवृद्धः।
ततः अल्पे एव काले अरित्रवस्त्राणि छिन्नानि अभवन्। तत्कारणतः नौका लक्ष्यविहीना जाता। तत्सर्वं दृष्ट्वा इतः परम् अस्माकं प्राणरक्षणं कष्टकरम् इति विचिन्त्य रूपधरः सैनिकान् आज्ञापितवान्, महता प्रयत्नेन चालनदण्डसाहाय्येन एव नौकां तीरं नयन्तु इति। सैनिकाः महता प्रयत्नेन नौकां तीरं नीतवन्तः। सर्वे मरणभयात् कम्पमानाः झञ्झावातस्य निर्गमनम् एव प्रतीक्षामाणाः स्थितवन्तः। दिनद्वयं तैः सूर्यः एव न दृष्टः। तृतीयदिने प्रातःकाले पूर्वदिशि सूर्योदयं दृष्ट्वा अतीव सन्तुष्टाः ग्रीक् योद्धाः पुनर्जन्म प्राप्तवन्तः इव महता सन्तोषेण नृत्यं कृतवन्तः। पुनरपि प्रयाणार्थं ते नौकाः सज्जीकृतवन्तः। अनन्तरं तेषां नौकाः विना विघ्नं वायुवेगेन गमनम् आरब्धवत्यः। 4 दिनानां प्रयाणस्य अनन्तरं रूपधरस्य नौकाः मलया आग्रां प्राप्तवत्यः। ततः उत्तरदिशि गम्यते चेत् रूपधरः स्वदेशम् इथाकां प्राप्तुं शक्नोति। किञ्चित् कालानन्तरं वायुवेगः न्यूनः जातः। तदा रूपधरः नौकाचालकान् आज्ञापितवान् यत् उत्तरदिशि गच्छन्तु इति। नौकाः प्रस्थिताः। तावती काले पुनः आरब्धः झञ्झावातः नौकाः कितीरातीरं प्रति वेगेन नीतवान्। 9 दिनानि यावत् अहोरात्रं वायुदेवेन रूपधरनौकाः कन्दुकः इव परिक्षिप्ताः। 10मे दिने तैः किञ्चन तीरं प्राप्तम्, किन्तु रूपधरेण तस्मिन् तीरे अधिककालं न स्थितम्, यतः तत्प्रदेशीयाः जनाः किञ्चन फलं खादन्ति स्म। बीजरहितानि तानि फलानि मधुरुचियुक्तानि भवन्ति स्म। तेषां फलानां खादनेन पूर्वतनघटनाः विषयाः वा विस्मृताः भवन्ति स्म। तेषां फलानां खादनानन्तरं सुरापानं कृतवन्तः इव मनुष्याः भावनालोके एव विहरन्तः भवन्ति स्म। तत्रत्याः जनाः आदिनं तानि फलानि खादन्तः आनन्देन नृत्यन्ति स्म। किन्तु एतं विचारं रूपधरः न जानाति स्म। रूपधरः तस्य अनुचराः च समुद्रतीरे एव पाकं सज्जीकृत्य भोजनं कृतवन्तः। भोजनानन्तरं रूपधरः द्वित्रान् अनुचरान् समीपम् आहूय उक्तवान्, एतत् प्रदेशीयाः जनाः कीदृशाः इति ज्ञात्वा आगच्छन्तु भवन्तः इति। रूपधरस्य आदेशानुसारं 3 ग्रीक् योद्धाः तत्प्रदेशस्य जनानां दर्शनार्थं गतवन्तः। तत्रत्याः जनाः ग्रीक् योद्धानां क्लेशं न उत्पादितवन्तः, अपि तु ते ग्रीक् योद्धेभ्यः खादितुं फलं दत्तवन्तः। रूपधरस्य अनुचराः तानि फलानि खादन्तः यदर्थं गतं तत् कार्यमेव विस्मृत्य आनन्देन भावनालोके विहरन्तः तत्रैव स्थितवन्तः। स्ववसतिस्थानं न प्रत्यागतवन्तः एव। सुदीर्घः कालः अतीतः चेदपि यदा अनुचराः न प्रत्यागताः तदा तान् अन्विष्यन् रूपधरः कैश्चित् सहचरैः सह गतवान्। वस्तुस्थितिं ज्ञातवान् सः। तत्रत्याः जनाः रूपधराय अपि खादितुं फलानि दत्तवन्तः, किन्तु रूपधरः परीक्षादृष्ट्या तानि फलानि दृष्टवान्। सन्देहम् अनुभवन् सः फलानि खादितुं न इष्टवान्। ये 3 अनुचराः फलानि खादित्वा सन्तोषेण विहरन्तः आसन् तान् बलात् नौकासमीपम् आनेतुम् उद्युक्तः रूपधरः।
तदा ते उक्तवन्तः, वयं भवता सह न आगमिष्यामः, अपि तु अत्रैव सन्तोषेण निवसामः वयम् इति। किन्तु रूपधरः तान् त्रीन् अपि बलात् रज्ज्वा बद्ध्वा नौकायाम् उपवेशितवान्। इतः परम् एतस्मिन् प्रदेशे स्थितिः अपायकरी इति विचिन्त्य सः ततः अग्रे गतवान्। तस्य अन्ये अनुचराः अपि तम् अनुसृतवन्तः। तदीयाः नौकाः कांश्चन मासान् यावत् समुद्रे एव प्रयाणं कुर्वत्यः कदाचित् रात्रिसमये कश्चित् तीरप्रदेशं प्राप्तवत्यः। सः कः प्रदेशः इत्यपि ज्ञातुं न शक्यम् आसीत् ग्रीक् जनैः, यतः यद्यपि आकाशे चन्द्रः आसीत् तथापि आकाशः मेघैः आवृतः आसीत् इत्यतः किमपि सम्यक् दृष्टिगोचरं न भवति स्म। अपि च समुद्रस्य उपरिभागे हिमं धूमः इव भासते स्म। अग्रिमविषयं प्रातःकाले चिन्तयाम इति विचिन्त्य ग्रीक् जनाः समुद्रतीरस्य सिकतासु एव शयनं कृतवन्तः, गाढनिद्रां प्राप्तवन्तः च। प्रातःकालानन्तरं ते शयनात् उत्थाय द्वीपसदृशं तं प्रदेशं पश्यन्तः, तत्रत्य प्रकृतिसौन्दर्यं पश्यन्तः च महान्तं सन्तोषम् अनुभूतवन्तः। सः द्वीपः विविधैः फलैः समृद्धः आसीत्। तत्रत्या भूमिः अपि फलवती आसीत्, किन्तु कुत्रापि कृषिकार्यस्य चिह्नम् अपि न दृश्यते स्म। तस्मिन् प्रदेशे जलव्यवस्था अपि उत्तमा आसीत्, अतः तत्र परिश्रमेण कृषिकार्यकरणस्य आवश्यकता न आसीत्। क्षेत्रे स्वयम् एव धान्यानि वर्धन्ते स्म। ग्रीक् जनाः तस्य द्वीपस्य अरण्यप्रदेशे यदा किञ्चित् दूरं गतवन्तः तदा तैः केचन अजाः दृष्टाः। अजाः दृष्टा अतीव सन्तुष्टाः ग्रीक् जनाः पुनः स्वनौकास्थानं गत्वा धनुर्बाणादिकं स्वीकृत्य आगतवन्तः। बाणप्रयोगैः अजान् मारयित्वा मारितान् अजान् पक्वा खादितवन्तः च। आदिनं ते पक्वम् अजमांसम् एव खादितवन्तः। तस्मिन् दिने तैः कुत्रापि न गतम्, अपि तु नौकास्थानसमीपे एव स्थितम्। सायंकालसमये तत्र जनानां वासचिह्नानि दृष्टानि। गृहेभ्यः बहिः निर्गच्छन् धूमः दृष्टः तैः। अजानां मेषाणां च खुरशब्दाः श्रुताः ग्रीक् जनैः। अनन्तरदिने प्रातःकाले सूर्योदयसमनन्तरं रूपधरः स्वकीयान् अनुचरान् उत्थाप्य एवम् उक्तवान्, एतस्य द्वीपस्य वासिनः नागरिकाः उत वनवासिनः इति ज्ञात्वा आगमिष्यामि अहम्। मम प्रत्यागमनानन्तरम् अग्रे किं करणीयम् इति चिन्तयाम। अत्रत्यानां जनानां दर्शनं कृत्वा मम आगमनसमये विलम्बः भवेत् कदाचित्, तथापि मम प्रत्यागमनपर्यन्तम् अपि भवन्तः सर्वे अत्रैव स्थित्वा नौकारक्षणं कुर्वन्तु। भवत्सु केनापि कुत्रापि न गन्तव्यं समूहं परित्यज्य इति। सर्वे अपि रूपधरस्य वचनम् अङ्गीकृतवन्तः। अनन्तरं रूपधरः स्वनौकाम् आरुह्य तीरपार्श्वे एव अग्रे गतवान्। अनतिदूरे एव दक्षिणतीरे कस्मिंश्चित् उन्नतभूप्रदेशे काचित् गुहा दृष्टा रूपधरेण। गुहां परितः लताः प्रवृद्धाः आसन्। गुहां परितः रक्षणार्थं काचित् उन्नता भित्तिः अपि निर्मिता आसीत्। भित्तिसमीपे बृहदाकारिकाः शिलाः, महाकारकाणि वृक्षमूलानि च आसन्।
रूपधरः स्वनौकां गुहायाः पुरतः संस्थाप्य स्वनाविकेषु उत्तमैः 12 वीरैः सह गुहां प्रति प्रस्थितः। प्रस्थानसमये अजचर्मितनिर्मिते स्यूते विशिष्टं किञ्चन पानीयं स्वीकृत्य सः प्रस्थितः। तत् पानीयम् अत्यन्तं विशिष्टम् आसीत्। पूर्वं रूपधरेण यदा इस्मारस् उपरि आक्रमणं कृतम् आसीत्, तदा तत्रत्यं कञ्चित् अर्चकं तस्य पत्नीं च न मारितवान् आसीत् अनुकम्पया। तस्य प्रतिफलरूपेण अर्चकः रूपधराय उपायनरूपेण सुरायुक्तान् चर्मस्यूतान् सुवर्णरजतादिकं च दत्तवान् आसीत्। सः अर्चकः तस्मिन् पानीये 20 गुणितं जलं योजयित्वा पिबति स्म। तथापि तस्य पानीयस्य माधुर्ये सुगन्धे वा न्यूनता न भवति स्म, अपि तु तत् पानीयम् अत्यन्तं रुचिकरं भवति स्म। रूपधरः अनुचरैः सह गुहां प्रविष्टवान्, किन्तु तस्यां गुहायां केऽपि न आसन्। अत्यन्तं विशालायां तस्यां गुहायां लघु लघु प्रकोष्ठाः निर्मिताः आसन्। तेषु प्रकोष्ठेषु मेषशिशवः अजशिशवः च आसन्। गुहायाः एकस्मिन् प्रकोष्ठे क्षीरमण्डेन निर्मितानि मधुरखाद्यानि आसन्। बहूनि पात्राणि क्षीरेण पूर्णानि आसन्। रूपधरस्य अनुचराः स्वनायकम् उक्तवन्तः, क्षीरमण्डनिर्मितानि एतानि मधुरखाद्यानि स्वीकृत्य इतः गच्छामः वयम् इति। अपरे केचन उक्तवन्तः, अत्र कोऽपि प्रष्टा नास्ति अस्माकम्। एतान् मेषशिशून् अजशिशून् च स्वीकृत्य इतः निर्गच्छामः इति। किन्तु रूपधरः एतत् न अङ्गीकृतवान्। अनन्तरं सर्वेऽपि आकण्ठं मण्डनिर्मितं मधुरखाद्यं खादितवन्तः। अनन्तरं तस्याः गुहायाः स्वामिनः प्रतीक्षां कृतवन्तः, तत्रैव उपविष्टवन्तः। काश्चन घण्टाः अतीताः। गुहायाः स्वामी आगतवान्। प्रथमं तस्य स्वामिनः मुखदर्शनं न जातम्। अत्यन्तं प्रकाशमानं काष्ठमेकं गुहायाः द्वारात् अन्तः आगत्य पतितम्। अनन्तरं गुहायाः स्वामी शिरः अवनमय्य अन्तः आगतवान्। मार्जारस्य दर्शनात् भीताः मूषकाः इव ग्रीक् जनाः भीत्या गुहायाः कोशेषु निलीय स्थितवन्तः। स्वामी गुहायाः अन्तः आगत्य पतितं काष्ठं हस्तेन गृहीत्वा मेषाणां समूहम् एकं गुहायाः अन्तः आनीतवान्। मेषाः अत्यन्तं दृढकायाः आसन्। मेषाणाम् अन्तः आगमनानन्तरं गुहायाः द्वारस्य अवरोधपूर्वकम् एकां महाशिलां स्थापितवान् गुहस्वामी। सा शिला सामान्यैः उन्नेतुं न शक्या एव। गुहास्वामिनः ललाटस्थम् एकम् एव नेत्रम् अग्निगोलः इव रक्तवर्णीयं सत् प्रकाशते स्म। दर्शनेन सः भयजनकः आसीत्। अनन्तरं सः मेषीणां दोहनं कृतवान्। सः मनुष्यः भालनेत्रजातीयः आसीत्। एतादृशाः बहवः तस्मिन् द्वीपे आसन्। तेषां व्यवस्थितं समाजजीवनं न आसीत्। अन्यस्य कष्टसुखानि न जानन्ति स्म ते। एकैकः अपि एकैकस्यां गुहायां निवसति स्म। एतादृशाः भालनेत्रराक्षसाः अन्येषां विषये न चिन्तयन्ति स्म। कृषिकार्यम् अपि न कुर्वन्ति स्म ते। तत्रत्या भूमिः फलवती आसीत् इत्यतः तत्र कृषिकार्यं विना एव गोधूमादीनि धान्यानि स्वयं वर्धन्ते स्म।
एते भालनेत्रजातीयाः राक्षसाः वर्षे एकवारं धान्यानां सङ्ग्रहं कुर्वन्ति स्म। इतरेषु समयेषु हरितायमानां समृद्धां भूमिं प्रति अजमेषादीन् नीत्वा चारयन्ति स्म। तत्रत्यानि पुष्टियुतानि तृणानि खादित्वा ते पशवः दृढकायाः शक्तिमन्तः च भवन्ति स्म। प्रभूतं क्षीरम् अपि यच्छन्ति स्म। एवम् आदिनं सूर्यास्तं यावत् पशूनां चारणं विना अन्यत् किमपि कार्यं न आसीत् तेषाम्। एते बहुभ्यः वर्षेभ्यः समुद्रतीरे एव निवसन्ति स्म। तथापि ते नौकानिर्माणम्, एकस्थानात् अपरस्थानं प्रति गमनं वा न जानन्ति स्म। अतः नागरिकतायाः परिचयः एव न आसीत् तेषाम्। ग्रीक्जनैः प्रविष्टायाः गुहायाः स्वामिना भालनेत्रराक्षसेन क्षीरस्य यत् दोहनं कृतं तस्य अर्धभागं स्वप्रसेवे स्थापितवान् सः। अवशिष्टं क्षीरं पानार्थं पात्रे स्थापितवान्। अनन्तरं सः अग्निं ज्वालितवान्। अग्निज्वालायाः प्रकाशे तेन ग्रीक्जनाः दृष्टाः। भयजनकः सः राक्षसः कुपितः सन् तीक्ष्णदृष्ट्या तान् ग्रीक्जनान् पश्यन् उच्चस्वरेण पृष्टवान्, भवन्तः के इति अनुवर्तते।